अपरं किंचिल मनशुद्धेन विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत् परीक्षते कथां वक्तुं सभायां संस्थिते शके सुधाकुम्भं गृहीत्वेव देवाः तत्र समागमन् शुकं नत्वा वदन् सर्वे स्वकार्यकुशलासुराः कथा सुधां प्रयच्छस्व गृहीत्वेव सुधामिमाम् एवं विनिमये जाते सुधाराज्ञा प्रवीयतां प्रभास्यामो वयं सर्वे श्रीमद्भागवतामृतं क्व सुधा क्व कथा लोके क्व काचः क्व मणिर्महान् ब्रह्मरादो विचारीवं तदा देवान् जहासः अभक्तां तांश्च विज्ञाय न ददौ स कथामृतं श्रीमद्भागवते वार्ता सुराणामपि दुर्लभा राज्ञो मोक्षं तथा वीक्ष्य पुरा धाता विस्मिता सत्यलोके तुलां बद्ध्वा दोलयन् साधनानि अन्यच लघून्यन्यानि जातानि गौरवेण इदं महल् तथा ऋषिगणाः सर्वे विस्मयं परमं ययुः मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ